श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे नवमः सर्गः। रावणादीनां जन्म। कस्यचिद्वथ कालस्य सुमाली नाम राक्षसः रसातलान्मर्त्यलोकं सर्वं वै विचचारः। नीलजीमूतसङ्काशः तप्तकाञ्चनकुण्डलः कन्यां दुहितरं गृह्य विना पद्ममिव श्रियं। राक्षसेन्द्रः स तु तदा विचरन् वै महीतले तदा पश्यत् स गच्छन्तं पुष्पकेण धनेश्वरम्। गच्छन्तं पितरं द्रष्टुं पुलस्त्य तनयं विभुं तं दृष्ट्वामरसङ्काशं स्वच्छन्दं तपनोपमम्। रसातलं प्रविष्टः सन् मर्त्यलोकात् स विस्मयः इत्येवं चिन्तयामास राक्षसानां महामतिः। किं कृतं श्रेय इत्येवं वर्धेमहि कथं वयम् अथाब्रवीत् सुतां रक्षः कैकसीं नाम नामतः। पुत्रिप्रदानकालोऽयं यौवनं तेति वर्तते प्रत्याख्यानाच्च भीतैस्त्वं न वरैः प्रतिगृह्यसे। त्वत्कृते च वयं सर्वे यन्त्रिता धर्मबुद्धयः त्वं हि सर्वगुणोपेता श्रीः साक्षादिव पुत्रिके। कन्यापितृत्वं दुःखं हि सर्वेषां मानकाङ्क्षिणां न ज्ञायते च कः कन्यां वरयेदिति कन्यके। मातुः कुलं पितृकुलं यत्र चैव प्रदीयते कुलत्रयं सदा कन्या संशये स्थाप्य तिष्ठति। सा त्वं मुनिवरं श्रेष्ठं प्रजापतिकुलोद्भवं भज विश्रवसं पुत्री पौलस्त्यं वरय स्वयम्। ईदृशास्ते भविष्यन्ति पुत्राः पुत्री न संशयः तेजसा भास्करसमः यादृशोऽयं धनेश्वरः। सा तु तद्वचनं श्रुत्वा कन्यका पितृगौरवात् तत्र गत्वा च सा तस्थौ विश्रवा यत्र तप्यते। एतस्मिन्नन्तरे राम पुलस्त्यतनयो द्विजः अग्निहोत्रम् उपातिष्ठत् चतुर्थ इव पावकः। अविचिन्त्य तु तां वेळां दारुणां पितृगौरवात् उपसृत्याग्रतस्तस्य चरणाधो मुखी स्थिता। विलिखन्ति मुहुर्भूमिम् अङ्गुष्ठाग्रेण भामिनी स तु तां प्रेक्ष्य शुश्रोणीं पूर्णचन्द्रनिभाननाम् अब्रवीत् परमोदारः दीप्यमानां स्वतेजसा। भद्रे कस्यासि दुहिता कुतो वा त्वमिहागता किं कार्यं कस्य वा हेतोः तत्त्वतो ब्रूहि शोभने। एवमुक्ता तु सा कन्या कृताञ्जलिरथाब्रवीत् आत्मप्रभावेन मुने ज्ञातुमर्हसि मे मतम्।
किन्तु मां विद्धि ब्रह्मर्षे शासनात् पितुरागतां कैकसीनाम नाम्नाहं शेषं त्वं ज्ञातुमर्हसि। स तु गत्वा मुनिर्ध्यानं वाक्यमेतदुवाचः विज्ञातं ते मया भद्रे कारणं यन्मनोगतम्। सुताभिलाषो मत्तस्ते मत्तमातङ्गगामिनी दारुणायां तु वेलायां यस्मात् त्वं मामुपस्थिता। शृणु तस्मात् सुतान् भद्रे यादृशान् जनयिष्यसि दारुणान् दारुणाकारान् दारुणाभिजनप्रियान्। प्रसविष्यसि शुश्रोणि राक्षसान् क्रूरकर्मणः। सा तु तद्वचनं श्रुत्वा प्रणिपत्याब्रवीद्वचः भगवन्नीदृशान् पुत्रान् त्वत्तोऽहं ब्रह्मवादिनः नेच्छामि सुदुराचारान् प्रसादं कर्तुमर्हसि। कन्यया त्वेव मुक्तस्तु विश्रवा मुनिपुङ्गवः उवाच कैकसीं भूयः पूर्णेन्दुरिवरोहिणीम्। पश्चिमो यस्तव सुतः भविष्यति शुभानने मम वंशानुरूपः सः धर्मात्मा च न संशयः। एवमुक्ता तु सा कन्या राम कालेन केनचित् जनयामास भीभत्सं रक्षोरूपं सुदारुणम्। दशग्रीवं महादंष्ट्रं नीलाञ्जनचयोपमं ताम्रोष्ठं 20 महास्यं दीप्तमूर्धजम्। तस्मिन् जाते तु तत्काले सज्ज्वालकबलाः शिवाः क्रव्यादाश्चापसव्यानि मण्डलानि प्रचक्रमुः। ववर्षरुधिरं देवः मेघाश्चखरनिस्वनाः प्रबभौ न च सूर्यो वै महोल्काश्चापतन् भुवि। चकम्पे जगति चैव ववुर्वाताः सुदारुणाः अक्षोभ्यः क्षुभितश्चैव समुद्रः सरितां पतिः। अथ नामाकरोत्तस्य पितामहसमः पिता दशग्रीवः प्रसूतोऽयं दशग्रीवो भविष्यति। तस्य त्वनन्तरं जातः कुम्भकर्णो महाबलः प्रमाणाद्यस्य विपुलं प्रमाणं नेह विद्यते। ततः शूर्पणखा नाम संजग्ने विकृतानना विभीषणश्च धर्मात्मा कैकस्याः पश्चिमः सुतः। तस्मिन् जाते महासत्त्वे पुष्पवर्षं पपातः नभस्थाने दुन्दुभयः देवानां प्राणदंस्तदा वाक्यं चैवान्तरिक्षे च साधु साध्विति तत्तथा। तौ तु तत्र महारण्ये ववृधाते महौजसौ कुम्भकर्णदशग्रीवौ लोकोद्वेगकरौ तदा। कुम्भकर्णः प्रमत्तस्तु महर्षीन् धर्मवत्सलान् त्रैलोक्यं भक्षयन् नित्यासन्तुष्टो विचचारः। विभीषणस्तु धर्मात्मा नित्यं धर्मे व्यवस्थितः
स्वाध्यायनियताहारः उवास विजितेन्द्रियः। अथ वैश्रवणो देवः तत्र कालेन केनचित् आगतः पितरं द्रष्टुं पुष्पकेण धनेश्वरः। तं दृष्ट्वा कैकसी तत्र ज्वलन्तमिव तेजसा आगम्य राक्षसी तत्र दशग्रीवमुवाचः। पुत्र वैश्रवणं पश्य भ्रातरं तेजसावृतं भ्रातृभावे समे चापि पश्यात्मानं त्वमीदृशम्। दशग्रीव तथा यत्नं कुरुष्वामितविक्रम यथा त्वमसि मे पुत्र भव वैश्रवणोपमः। मातुस्तद्वचनं श्रुत्वा दशग्रीवः प्रतापवान् अमर्षमतुलं लेभे प्रतिज्ञां चाकरोत्तदा। सत्यं ते प्रतिजानामि भ्रातृतुल्योऽधिकोऽपि वा भविष्याम्योजसा चैव सन्तापं त्यज हृद्गतम्। ततस्तेनैव कोपेन दशग्रीवः सहानुजः चिकीर्षुर्दुष्करं कर्म तपसे धृतमानसः। प्राप्स्यामि तपसा कामम् इति कृत्वाध्यवस्य च आगच्छदात्मसिद्ध्यर्थं गोकर्णस्याश्रमं शुभम्। स राक्षसस्तत्र सहानुजस्तदा तपश्चकारातुलमुग्रविक्रमः अतोषयच्चापि पितामहं विभुं ददौ स तुष्टश्च वरान् जयावहान्। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 9मः सर्गः।